अथाष्टात्रिंशः सर्गः। स तु कृत्वा सुवेलस्य मतिमारोहणम् प्रति लक्ष्मणानुगतो रामः सुग्रीवमिदमब्रवीत्। विभीषणम् च धर्मज्ञमनुरक्तम् निशाचरम् मन्त्रज्ञम् च विधिज्ञम् च श्लक्ष्मया परया गिरा। सुवेलम् साधु शैलेन्द्रमिमम् धातुशतैश्चितम् अध्यारोहामहे सर्वे वत्स्यामोऽत्र निशामिमाम्। लङ्काम् चालोकयिष्यामो निलयम् तस्य रक्षसः येन मे मरणान्ताय हृता भार्या दुरात्मना। येन धर्मो न विज्ञातो न वृत्तम् न कुलम् तथा राक्षस्या नीचया बुद्ध्या येन तद्गर्हितम् कृतम्। तस्मिन्मे वर्तते रोषः कीर्तिते राक्षसाधमे यस्यापराधान्नीचस्य वधम् द्रक्ष्यामि रक्षसाम्। एको हि कुरुते पापम् कालपाशवशम् गतः नीचेनात्मापचारेण कुलम् तेन विनश्यति। एवम् सम्मन्त्रयन्नेव सक्रोधो रावणम् प्रति रामः सुवेलम् वासाय चित्रसानुमुपारुहत्। पृष्ठतो लक्ष्मणश्चैनमन्वगच्छत्समाहितः सशरम् चापमुद्यम्य सुमहद्विक्रमे रतः। तमन्वारोहत् सुग्रीवः सामात्यः स विभीषणः हनुमानम् गदो नीलो मैन्दो द्विविद एव च। गजो गवाक्षो गवयः शरभो गन्धमादनः पनसः कुमुदश्चैव हरोरम्भश्च यूथपः जाम्बवांश्च सुषेणश्च ऋषभश्च महामतिः दुर्मुखश्च महातेजास्तथा शतबलिः कपिः। एते चान्ये च बहवो वानराः शीघ्रगामिनः ते वायुवेगप्रवणास्तङ्गिरिम् गिरिचारिणः। अध्यारोहन्त शतशः सुवेलम् यत्र राघवः ते त्वदीर्घेण कालेन गिरिमारुह्य सर्वतः। ददृशुः शिखरे तस्य विषक्तामिव खेपुरीम् ताम् शुभाम् प्रवरद्वाराम् प्राकारवरशोभिताम्। लङ्काम् राक्षससम्पूर्णाम् ददृशुर्हरियूथपाः प्राकारवरसंस्थैश्च तथा नीलैश्च राक्षसैः। ददृशुस्ते हरिश्रेष्ठाः प्राकारमपरम् कृतम्। ते दृष्ट्वा वानराः सर्वे राक्षसान् युद्धकाङ्क्षिणः मुमुचुर्विविधान्नादांस्तस्य रामस्य पश्यतः। ततोस्तमगमत्सूर्यः सन्ध्यया प्रतिरञ्जितः पूर्णचन्द्रप्रदीप्ता च क्षपा समतिवर्तत। ततः स रामो हरिवाहिनीपतिर्विभीषणेन प्रतिनन्द्य सत्कृतः। स लक्ष्मणो यूथपयूथसंयुतः सुवेलपृष्ठेऽन्यवसद्यथा सुखम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 38 सर्गः।